आदरणीय कुलाधिपति न्यायमूर्ति डॉक्टर मुकुंद काम शर्मा महोदय, मान्य विशिष्ट अतिथि डॉक्टर विवेक देवराय महोदय, सर्वे विद्वांसः प्राध्यापकाः छात्राः च, अस्मिन् दीक्षांत महोत्सवे समागत्य अहम् आनन्दम् अनुभवामि। प्रथमं तान् विदुषः अभिनन्दामि ये अद्य उपाधि विशेषणेन सन्मानिताः। तेषां दीर्घकालिक संस्कृत सेवायाः फलमस्ति यत् अद्यापि महनीय संस्कृत परंपरा जीवति इति। एतेषां विद्या विनय संपन्नं तपोमयं च जीवनं सर्वेषां छात्राणां कृते आदर्शभूतं प्रेरणादायकं च अस्ति। परंपरया दीक्षितान् संस्कृत संस्कृति संरक्षकान् एतान् विदुषः अहं सादरं नमामि। अस्मिन् अवसरे अहं सर्वेभ्यः स्नातकेभ्यः आचार्येभ्यः च वर्धपनानि विज्ञापयामि येषां छात्राः अद्य उपाधिं लभन्ते। विद्यापीठस्य गुणवत्ताकारणेन छात्राणां प्रतिष्ठा वर्धते। छात्राणां गुणवत्ताकारणेन विद्यापीठस्य प्रतिष्ठा वर्धते। छात्राणां विद्यापीठस्य चेति उभयो प्रतिष्ठाया वर्धने आचार्याणां गुणवत्ता कारणं भवति। अस्मिन् अवसरे अहम् आशासे यत् छात्राणाम् आचार्याणां विद्यापीठस्य इति सर्वेषां प्रतिष्ठा वर्धताम् इति। एतत् संस्कृत विद्यापीठम् अस्ति। यदि कश्चन एतस्य विद्यापीठस्य परिसरं प्रविशति तर्हि सः संस्कृतम् एवं शृणुयात्, संस्कृतमेव पश्येत्। सर्वः अपि छात्रः संस्कृत भाषया वदेत्। सर्वा अपि कक्षा संस्कृत माध्यमेन भवेत्। अत्रत्या एकैका भीतिः अपि संस्कृतस्य प्रतिध्वनि कुर्यात्। तदा एव संस्कृत विद्यापीठमिति नाम सार्थकं भविष्यति। संस्कृतस्य स्नातकोत्तर पदवीधरा बहवः भवन्ति। प्रमाणपत्र मात्रं न पर्याप्तम्। शास्त्रेषु तत्स्पर्शी ज्ञानम् आवश्यकम्। अस्य विद्यापीठस्य एकैकः अपि छात्रः ज्ञानवान्, विनयवान्, कृतिमान्, शीलवान् च भवेत् इति अहम् आशासे। यथा गुरु तथा शिष्यः। अतः यदि गुरु अध्ययन तत्पर तर्हि छात्र अपि अध्ययन तत्पर भवति। यदि गुरुः अन्य कार्य मग्न तर्हि शिष्या अपि अन्य कार्य मग्ना भवन्ति। श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य गुरुवः अध्ययने अध्यापने च तत्परता भूत्वा विद्यापीठस्य शोभां वर्धयेयुः इति अहम् आशासे। सर्वस्य अपि शिक्षकस्य प्रेमत्रयं भवेत्। पाठविषये प्रेम, पाठने प्रेम, छात्रे प्रेम इति। अस्य विद्यापीठस्य सर्वे प्राध्यापकाः एतेन प्रेमत्रयेण विद्यापीठस्य वातावरणं, गरिमानं, शोभां च वर्धयिष्यन्ति इति मम विश्वासः। परस्पर स्नेहेन, परस्पर सहकारेण च कार्यशक्ति अधिका भवति। विद्यापीठस्य प्राध्यापकेषु, छात्रेषु, कर्मचारीषु च परस्पर भावकेयं भवेत्, परस्पर पूरकता भवेत्। अपि च विद्यापीठीय कार्येषु सर्वेषां परस्पर सहयोग भवेत् इति अहम् आशासे। एतेन विद्यापीठस्य गौरवम् अधिकं भविष्यति, अर्थात् आचार्याणां गौरवम् अधिकं भविष्यति, अर्थात् संस्कृतस्य गौरवम् अधिकं भविष्यति। अद्य विद्यालयेषु, महाविद्यालयेषु च संस्कृत शिक्षकम् अन्य भाषा माध्यमेन भवति।
तत्र परिवर्तनम् अपेक्षितम्। संस्कृतस्य पाठनं संस्कृत माध्यमेन भवेत्। एतदर्थं सर्वप्रथम शिक्षाशास्त्री पाठ्यक्रमस्य परिवर्तनं करणीयम्। शिक्षाशास्त्री छात्राणां भाषाभ्यासः कारणीयः। संस्कृत शिक्षकस्य संस्कृत भाषा कौशलानि प्रथमं भवेयुः। अहम् आशासे यत् भवन्तः एतस्मिन् विषये अवश्यं चिन्तयिष्यन्ति इति। अहं श्रुतवती यत् अस्मिन् विद्यापीठे महिला छात्रावास नास्ति इति। तेन कारणेन अधिकाः महिला अत्र प्रवेशं न स्वीकुर्वन्ति इति। अतः समस्या निवारणाय अहम् इच्छामि यत् अत्र महिला छात्रावासः भवेत्। तदर्थं प्रस्तावः दीयताम् इति। संस्कृत वाङ्मयं नाम अपारं ज्ञानभण्डारम्। तस्मिन् निहितानाम् अमूल्यरत्नानां गवेषणं करणीयम्। तस्य शोधकारस्य अनुकूलता सम्पादनाय तादृशः ग्रन्थालयः आवश्यकः यत्र संस्कृतसम्बद्धाः सर्वे ग्रन्थाः एकत्र लभ्यन्ते इति। तदा एव देशविदेशेभ्यः संशोधकाः आगत्य सन्दर्भग्रन्थानां परिशीलनं कुर्युः। एषः एव सङ्कल्पः पूर्वप्रधानमन्त्रिणः श्रीमतः लाल बहादुर शास्त्री महोदयस्य अपि आसीत्। अतः अहम् अद्य इच्छां प्रकटयामि यत् श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठ परिसरे एक केंद्रीय संस्कृत ग्रंथालयः स्थापितः भवेत् इति। अन्ते अहम् आशां करोमि यत् विद्यापीठस्य संपर्क भाषा संस्कृतं भवेत्। शिक्षणं माध्यमं भाषा संस्कृतं भवेत्। कक्षा भाषा संस्कृतं भवेत्। क्रीडांगण भाषा संस्कृतं भवेत्। प्राध्यापक प्रकोष्ठस्य भाषा संस्कृतं भवेत्। छात्राणां स्नेहजल्पनस्य भाषा संस्कृतं भवेत्। ग्रन्थेषु विद्यमाना भाषा मुखेषु भवेत् इति। पुनः सर्वेषाम् अभिनन्दनं कृत्वा अहं भाषणात् विरमामि। वदतु संस्कृतं, जयतु भारतम्।